ॐ देवं तर्पयामि नमः ॐ देवं तर्पयामि नमः ॐ देवं तर्पयामि नमः ॐ ॐषिं तर्पयामि नमः ॐ ॐषिं तर्पयामि नमः ॐ ॐषिं तर्पयामि नमः ॐ पितृण तर्पयामि नमः ॐ पित्रीं तर्पयामि नमः ॐ पित्रीं तर्पयामि नमः ॐ गुरुं तर्पयामि नमः ॐ गुरुं तर्पयामि नमः ॐ परं गुरुं तर्पयामि नमः ॐ परापरुरुं तर्पयामि नमः ॐ परापरगुरुं तर्पयामि नमः ॐ परापर गुरुं तर्पयामि नमः ॐ परमेष्टिगुरुं तर्पयामि नमः ॐ परमेष्टिगुरुं तर्पयामि नमः ॐ परमेगुरुं तर्पयामि नमः ॐ क्रीं श्रीमद्दक्षिणकलिकां तर्पयामि स्वाहा ॐ क्रीं श्रीमद्दक्षिणकलिकां तर्पयामि स्वाहा ॐ क्रीं श्रीमद्दक्षिणकलिकां तर्पयामि स्वाहा ॐ कहलादवर्ण पञ्चदशशक्तिं तर्पयामि स्वाहा ॐ कह्लादवर्णं पञ्चदशशक्तिं तर्पयामि स्वाहा ॐ कह्लादवर्णं पञ्चदशशक्तिं तर्पयामि स्वाहा ॐ ब्रह्मदष्टशक्तिं तर्पयामि स्वाहा ॐ ब्रह्मदष्टशक्तिं तर्पयामि स्वाहा ॐ ब्रह्मदष्टशक्तिं तर्पयामि स्वाहा ॐ हौ शूं यां रां लां वां आं क्रों महाकालभैरव सर्वविघ्ननाशय नाशय ह्रीं श्रीं हुं फट् महाकालभैरवं तर्पयामि नमः महा। ॐ अशीतङ्गभैरवं तर्पयामि नमः ॐ अशीतङ्गभैरवं तर्पयामि नमः ॐ अशीतङ्गभैरवं तर्पयामि नमः ॐ क्रीं श्रीमद्दक्षिणकालिकायां सपरिवारं तर्पयामि श्वाहा ॐ क्रीं श्रीमद्दक्षिणकालिकाय स परिवरन् तर्पयामि श्वाहा ॐ क्रीं श्रीमद्दक्षिणकालिकाय स परिवहरन् तर्पयामि श्वः ॐ सर्वमङ्गलमङ्गले शिवे सर्वार्थसाधिके शरण्य त्र्यम्बके गौरी नारायणी नमस्तु ते सृष्टिस्थितिविनाशानां शक्तिभूते सनातनी गुणाश्रय गुणमयी नारायणी नमस्तु ते शरणागतदीनार्त परित्राणपरायणे सर्वशार्ति हरे देवी नारायणि नमस्तु जयन्ति मङ्गलकाली भद्रकाली कपालिनी दुर्गाशिव शमधत्री श्वाहा श्वध नमस्तु ते ॐ काली काली महाकाली कालिके पापहारिणी धर्मकामप्रदे देवी नारायणि नमस्तु ते